ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्तिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते आत्मनेपदप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र त्रयोदशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोदशे पाठे तत्र सर्वादौ तावत् वयं पठितवन्तः सम्प्रतिभ्यामनाध्याने इति सूत्रे योगविभागविचारम्। तत्रोक्तम् अनाध्याने इति योगो विभज्यते, तत्सामर्थ्यात् अकर्मकाच्च इति प्राप्तिरपि बाध्यते। तत्र अनन्तरस्य विधिर्वा भवति प्रतिषेधो वा इति न्यायेन अकर्मकाच्च इति लब्धस्यापि बाधः अत्र भवति। योगविभागस्य तु प्रयोजनमुक्तमेव। तेन मातरं मातुः वा सञ्जानाति इति प्रयोगः सिद्धः भवति इत्युक्तम्। ततः मातुः सञ्जानाति इत्यत्र कर्मणः शेषत्वविवक्षायां षष्ठी भवति इत्युक्तम्। तदनन्तरम् अस्माभिः भासनोपसम्भाषाज्ञानयत्नविमत्युपमन्त्रणेषु वदः इति अग्रिमं सूत्रं पठितम्। तत्र उपसम्भाषोपमन्त्रणे धातोर्वाच्ये स्तः इति उक्तम्। इतरे तु ये वर्तन्ते अर्थाः ते प्रयोगोपाधयः वर्तन्ते इति सम्मानोत्सञ्जनाचार्ये इति इत्यादि सूत्रवत् अत्रापि स्पष्टतया उक्तम्। प्रकृते के धातोः अर्थाः भवितुमर्हन्ति भासनादिषु, के च तत्र नाम तत्र प्रयोगोपाधयः अर्थाः भवन्ति इति। तत्र क्रमशः उदाहरणानि दृष्टानि। शास्त्रे वदते भासमानो ब्रवीति इत्यर्थः। द्वितीये अर्थे उपसम्भाषा उपसान्त्वनं, तस्य उदाहरणं दत्तं भृत्यादीन् उपवदते सान्त्वयतीत्यर्थः। ततः ज्ञाने उदाहरणमुक्तं शास्त्रे वदते, यत्ने क्षेत्रे वदते, विमतौ क्षेत्रे विवदन्ते। उपमन्त्रणार्थे उपवदते प्रार्थयते इत्यर्थः इत्युक्तम्। उपमन्त्रणम् उपच्छन्दनम् इति च मूले उक्तम्। ततः व्यक्तवाचान् समुच्चारणे इति सूत्रं पठितं। मनुष्यादीनां सम्भूयोच्चारणे वदेः आत्मनेपदं स्यात्, सम्प्रवदन्ते ब्राह्मणाः इति तत्र उदाहरणं दृष्टं। नेह सम्प्रवदन्ति खगाः, सम्प्रवदन्ति खगाः इत्यत्र तु न भवति। ततः अग्रे अनोरकर्मकात् इति सूत्रम् अग्रिमम् अस्माभिः पठितं, पठ्यमानं च अस्ति। व्यक्तवाग्विषयात् अनुपूर्वात् अकर्मकात् वदेः आत्मनेपदं स्यात् इति सूत्रस्य अर्थः दृष्टः। ततः
उदाहरणमत्र दृष्टम् अनुवदते कठः कलापस्य इति। इति एतावत् पर्यन्तः मूले ग्रन्थः पठितः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अनोरकर्मकात् व्यक्तवाचामित्यनुवृत्तं विषयषष्ठ्यन्तम् आश्रीयते समुच्चारणेति निवृत्तं तदाह व्यक्तवागविषयादिति मनुष्यकृतृगादित्यर्थः अनुवदते इति अनुस्सादृश्ये तुल्यार्थैरतरोपमाभ्यामिति षष्ठी कठः कलापेन तुल्यं वदतीत्यर्थः। वस्तुतस्तु शेषषष्ठीत्येवोचितं तुल्यार्थैः इत्यत्र अतरोपमाभ्यामिति पर्युदासेन अनव्ययानामेव तुल्यार्थानां ग्रहणात्। अन्यथा चन्द्र इव मुखमित्यादावपि तृतीया षष्ठ्योरापत्तेरित्यलम् इति एतावत्पर्यन्तः व्याख्याभागः अस्माभिः पठितः। एतावान् विशेषः गते पाठे प्रवृत्तः अयम् आत्मनेपदप्रकरणस्य त्रयोदशः पाठः प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे आत्मनेपदप्रकरणस्यास्य चतुर्दश अग्रिमः एष पाठः आरब्धो भवति। अग्रे मूले अनोरकर्मकात् इत्यत्र प्रत्युदाहरणम् उपस्थाप्यमानं वर्तते। तत्र पृच्छति अकर्मकात् इति किम् इति पृच्छति। उक्तम् अनुवदति एवं किल। अत्र अनु उपसर्गपूर्वकस्य वद इति धातोः अकर्मकत्वं नास्ति, प्रकृते सकर्मकत्वमेव अस्ति। अतः अत्र आत्मनेपदविधानं न भवति। अनुवदते कठः कलापस्य इत्यत्र तु अकर्मकत्वमेव भवति। तत् कथं भवति तदस्माभिः गते पाठे पठितमेव। सम्यक्। ततः अनु उपसर्गपूर्वकस्य वदधातोः एतावता अस्माभिः रूपाणि नोक्तानि खलु। अस्तु वदामः। नाम परस्मैपदपक्षे, आत्मनेपदपक्षे तु उक्तानि। अनुवदति, अनुवदतः, अनुवदन्ति, अनुवदसि, अनुवदद्धः, अनुवदथ, अनुवदामि, अनुवदावः, अनुवदामः। लिटि अनुवाद, अनुवादतुः, क्षन्तव्यः, अनुदत्तुः, अनुदुः, अनुवदिथ, अनुदथुः, अनुद, अनुवाद, अनुवद, अनुदिव, अनुदिम। लुटि अनुवदिता, अनुवदितारु, अनुवदितारः, अनुवदितासि, अनुवदितास्थः, अनुवदितास्थ, अनुवदितास्मि, अनुवदितास्वः, अनुवदितास्मः। लृटि अनुवदिष्यति, अनुवदिष्यतः, अनुवदिष्यन्ति, अनुवदिष्यसि, अनुवदिष्यत्थः, अनुवदिष्यथ, अनुवदिष्यामि, अनुवदिष्यावः, अनुवदिष्यामः। लोटि अनुवदतु, अनुवदतात्, अनुवदताम्, अनुवदन्तु, अनुवद, अनुवदतात्, अनुवदतम्, अनुवदत, अनुवदानि, अनुवदाव, अनुवदाम। लङि अन्वदत्, अन्ववदत्, अन्ववद, अन्ववदताम्, अन्ववदन्, अन्ववदः, अन्ववदतम्, अन्ववदत, अन्ववदम्, अन्ववदाव, अन्ववदाम। विधेयि अनुवदेत्, अनुवदेताम्, अनुवदेयुः, अनुवदेः, अनुवदेतम्, अनुवदेत, अनुवदेयम्, अनुवदेव, अनुवदेम। आशिलिङि अनुद्यात्, अनुद्यास्ताम्, अनुद्यासुः, अनुद्याः, अनुद्यास्तम्, अनुद्यास्त, अनुद्यासम्, अनुद्यास्व, अनुद्यास्म। लुङि
अन्ववादीत अन्ववादिष्टाम् अन्ववादिषुः अन्ववादीः अन्ववादिष्टम् अन्ववादिष्ट अन्ववादिषम् अन्ववादिष्व अन्ववादिष्मल्रि अन्ववदिष्यत् अन्ववदिष्यताम् अन्ववदिष्यन् अन्ववदिष्यः अन्ववदिष्यतम् अन्ववदिष्यत अन्ववदिष्यम् अन्ववदिष्याव अन्ववदिष्याम। इमानि रूपाणि अत्र भवन्ति। इतोपि प्रत्युदाहरणम् उपस्थापयति। व्यक्तवाचां किम् अनुवदति वीणा इत्यस्ति। प्रकृते वीणा या अस्ति तस्याः वाक् व्यक्ता न भवति। अज्जहल् विभागपुरस्सरं स्फुटतया तस्याः वाक् न श्रूयते। अतः अत्र अनु उपसर्गपूर्वकतया वदधातोः आत्मनेपदत्वं न भवति, परस्मैपदविधानमेव भवति। नाम वीणा अनुवादं कथं कर्तुं शक्नोति इति चेत् यथा केनापि गायनं क्रियमाणमस्ति तर्हि वीणायाः वादनं यदि केनापि क्रियमाणमस्ति तद्वदेव अनुकरणं कुर्वता वादनं क्रियमाणं यदि अस्ति तदा तादृशे सन्दर्भे कदाचित् वक्तुं शक्नुयाम्। अथवा प्रकारान्तरेण अर्थसङ्गतिः अत्र प्रत्युदाहरणस्य चिन्तनीया स्यात्। अस्तु इति एतावान् विशेषः तत्र अनोरकर्मकात् इति सूत्रस्थः भवति। अधुना वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते विभाषा विप्रलापे इति। तत्र विभाषा इति प्रथमान्तं भवति, विप्रलापे इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र व्यक्तवाचां समुच्चारणे इत्यनुवर्तते इति कथयति व्याख्याता। एवं खलु? तत्र विरुद्धोक्तिर्विप्रलापः। विप्रलापः नाम विरुद्धोक्तिः। तदाह विरुद्धोक्तिरूपे इति सूत्रार्थं पश्यामः मूले। विरुद्धोक्तिरूपे व्यक्तवाचां समुच्चारणे उक्तं वा स्यात्। किमुक्तं नाम आत्मनेपदविधानं विकल्पेन स्यात् इति भावः। उदाह्रियते किं? विप्रवदन्ते विप्रवदन्ति वा वैद्याः इति। एवं खलु? अत्र अर्थः कः? नाम मिथः विरुद्धं कथयन्ति इति। मिथः विरुद्धोक्तिं कुर्वन्ति इति। नाम कश्चन वैद्यः किमपि वदति, यद्वदति तस्य विपरीतम् अन्यः वैद्यः कथयति इति कदाचित् जायते वैद्येषु, किम् अन्येषु अपि जनेषु बहुषु तथा सम्पद्यते। एवं खलु? अतः अत्र वि अपि च प्र इति उपसर्गद्वयम् एतादृशस्य तत्र विरुद्धोक्तिकथनाय उदाहरणेषु दृश्यते। अतः तादृशमेव उदाहरणमत्र उपस्थाप्यमानं वर्तते। तत्र वि प्र इति आभ्याम् उपसर्गाभ्यां वदधातोः आत्मनेपदे सति विप्रवदते मूले तु बहुवचने अस्ति, परन्तु वयं वदामः तत्र एकवचने द्विवचने अपि प्रयोगः भवितुमर्हति। कुतः इति चेत् विरुद्धोक्तिः कदाचित् एकस्यापि भवितुमर्हति खलु। सः किञ्चित् अधुना यद् वदन्नस्ति कदाचित् अग्रिमक्षणे
स्वस्यैव वचनस्य विरुद्धं किमपि वदेत्। यतः विरुद्धोक्तिरूपे व्यक्तवाचान् समुच्चारणे इति उच्यते। वाचां समुच्चारणं विरुद्धोक्तिरूपं तु एकेनापि शक्यते, द्वाभ्यामपि शक्यते, बहुभिः अपि शक्यते। सम्यक्। तत्र लटि विप्रवदते, विप्रवदयते, विप्रवदन्ते, विप्रवदसे, विप्रवदेथे, विप्रवदध्वे, विप्रवदे, विप्रवदावहे, विप्रवदामहे। लिटि विप्रोदे, ततः द्विवचने विप्रोदाते, विप्रोदिरे, विप्रोदिषे, विप्रोदाथे, विप्रोदिध्वे, विप्रोदे, विप्रोदिवहे, विप्रोदिमहे। सम्यक्। लुटि विप्रवदिता, विप्रवदितारौ, विप्रवदितारः, विप्रवदितासे, विप्रवदितासाथे, विप्रवदिताध्वे, विप्रवदिताहे, विप्रवदितास्वहे, विप्रवदितास्महे। लृटि विप्रवदिष्यते, विप्रवदिष्येते, विप्रवदिष्यन्ते, विप्रवदिष्यसे, विप्रवदिष्येथे, विप्रवदिष्यध्वे, विप्रवदिष्ये, विप्रवदिष्यावहे, विप्रवदिष्यामहे। लोटि विप्रवदतां, विप्रवदेतां, विप्रवदन्तां, विप्रवदस्व, विप्रवदेथां, विप्रवदध्वं, विप्रवदै, विप्रवदावहै, विप्रवदामहै। ततः लङि आम् व्यप्रावदता, क्षन्तव्यं, विप्रावदत इत्येव विप्रावदता, विप्रावदेतां, विप्रावदन्त, विप्रावदथाः, विप्रावदेथां, विप्रावदध्वं, विप्रावदे, विप्रावदावहि, विप्रावदामहि। विधिः विप्रवदेत, विप्रवदेयातां, विप्रवदेरन्, विप्रवदेथाः, विप्रवदेयाथां, विप्रवदेध्वं, विप्रवदेय, विप्रवदेवहि, विप्रवदेमहि। आशीलिङ्गि विप्रोदिशीष्ट, विप्रोदिशीयास्तां, विप्रोदिशीरन्, विप्रोदिशीष्ठाः, विप्रोदिशीयास्थां, विप्रोदिशीढ्वं, विप्रोदिशीय, विप्रोदिशीवहि, विप्रोदिशीमहि। ततः लुङि विप्रावदिष्ट, विप्रावदिषातां, विप्रावदिषत, विप्रावदिष्ठाः, विप्रावदिषाथां, विप्रावदिष्ठं, विप्रावदिषि, विप्रावदिष्वहि, विप्रावदिष्महि। लृङि विप्रावदिष्यत, विप्रावदिष्येतां, विप्रावदिष्यन्त, विप्रावदिष्यथाः, विप्रावदिष्येथां, विप्रावदिष्यध्वं, विप्रावदिष्ये, विप्रावदिष्यावहि, विप्रावदिष्यामहि। इति परस्मैपद आत्मनेपदपक्षे। परस्मैपदपक्षे विप्रवदन्ति इत्यपि उक्तं खलु, समाने एव अर्थे। तत्र रूपाणि वदामः। विप्रवदन्ति, विप्रवदति, विप्रवदतः, विप्रवदन्ति, विप्रवदसि, विप्रवदथः, विप्रवदथ, विप्रवदामि, विप्रवदावः, विप्रवदामः। लिटि विप्रोवाद, विप्रोदतुः, विप्रोदुः, विप्रोवदिथ, विप्रोदथुः, विप्रोद, विप्रोवाद, विप्रोवद, विप्रोदिव, विप्रोदिम। लुटि विप्रवदिता, विप्रवदितारौ, विप्रवदितारः, विप्रवदितासि, विप्रवदितास्थः, विप्रवदितास्थ, विप्रवदितास्मि, विप्रवदितास्वः, विप्रवदितास्मः। लृटि विप्रवदिष्यति, विप्रवदिष्यतः, विप्रवदिष्यन्ति, विप्रवदिष्यसि, विप्रवदिष्यत्थः, विप्रवदिष्यथ, विप्रवदिष्यामि, विप्रवदिष्यावः, विप्रवदिष्यामः। लोटि विप्रवदतु, विप्रवदतात्, विप्रवदतां, विप्रवदन्तु, विप्रवद, विप्रवदतात्, विप्रवदतं, विप्रवदत, विप्रवदानि, विप्रवदाव, विप्रवदाम। लङि विप्रावदत्, विप्रावदतां, विप्रावदन्, विप्रावदः, विप्रावदतं, विप्रावदत, विप्रावदं, विप्रावदाव, विप्रावदाम। विधिः विप्रवदेत्, विप्रवदेतां, विप्रवदेयुः,
विप्रवदेः विप्रवदेतं विप्रवदेत विप्रवदेयं विप्रवदेव विप्रवदेम आशिरी विप्रोद्यात् विप्रोद्यास्तां विप्रोद्यासुः विप्रोद्याः विप्रोद्यास्तं विप्रोद्यास्त विप्रोद्यासं विप्रोद्यास्व विप्रोद्यास्म लुङि विप्रावादीत् विप्रावादिष्टां विप्रावादिषुः विप्रावादीः विप्रावादिष्टं विप्रावादिष्टा विप्रावादिषं विप्रावादिष्व विप्रावादिष्म लृङि विप्रावादिष्यत् विप्रावादिष्यतां विप्रावादिष्यन् विप्रावादिष्यः विप्रावादिष्यतं विप्रावादिष्यत विप्रावादिष्यं विप्रावादिष्याव विप्रावादिष्याम इति इमानि अत्र रूपाणि भवन्ति। समीचीनम्। ततः एतत् सूत्रगतः विशेषोऽपि सम्पन्नः। इदानीम् अग्रिमं सूत्रम् अस्माभिः अत्र पठ्यते। सूत्रम् अग्रिमं भवत्येवम् अवात्क्रः एवं खलु। तत्र अवादु पञ्चम्यन्तं भवति, क्रः इति अपि पञ्चमी विभक्तेः एकवचनान्तं भवति। कथयति आत्मनेपदमिति शेषः व्याख्याता कथयति अनुदात्तङ्गित आत्मनेपदमित्यतः आत्मनेपदमित्येतस्य अनुवर्तनं भवति इति भावः। अग्रे कथयति गृ इत्यस्य प्र इति पञ्चमी एवं खलु। गृ इत्यस्य पञ्चमी विभक्तेः एकवचनं ग्र इति कुतः प्रकृतिवदनुकरणम् इत्यस्य अनित्यत्वात् ऋतिधातोः इति न भवति। प्रकृतेः अनुकरणं यदि प्रातिपदिकत्वेन क्रियमाणमस्ति ऋत इद्धातोः इति तु न भवति, अन्यथा गिरः इति किमपि भवति स्म। तत् प्रकृते यथा अस्ति धातुः तथैव तस्य स्वीक्रियते रूपं। ततः ङसि परतः यण क्रियते, तत्र ग्रह इति उच्यते। कथयति तदनित्यत्वे इदमेव मानं प्रकृतिवदनुकरणम् इत्यस्य अनित्यत्वं कथयितुम् अवाद्ग्रहः इति अथवा ग्रो यङि इत्यपि अस्ति वा इति स्मरामि। इदमेव मानम्, इदमेव प्रमाणं भवति इति भावः। अन्यथा अत्रापि प्रकृतिवदनुकरणं कृतं चेत् तर्हि प्रकृतेः यथा इदादेशः ऋतिधातोः इत्यनेन विहितः तर्हि प्रकृतेपि अभविष्यत्, परन्तु तथा तु न दृश्यते। एवं खलु इति अस्ति। तर्हि कसूत्रार्थः चेत् अव इति उपसर्गपूर्वकात् अथवा अव इति उपसर्गात् परतः गृ इति धातुः निगरणार्थः एवं खलु भवति यदि, तर्हि तस्मात् आत्मनेपदप्रत्ययस्य विधानं भवति इति सूत्रस्य अर्थः। उदाहरणं पश्यामः। अवगिरते इत्यत्र लटि रूपाणि वदामः। तत्र तुदादिगणे यथा रूपाणि पठितानि खलु तद्वद्व्यवस्था, परन्तु आत्मनेपदत्वम् अत्र भवति, आत्मनेपदित्वम् अस्य अत्र भवति इति मनसि स्थापनीयम्। अवगिरते अवगिरेते अवगिरन्ते अवगिरसे अवगिरेथे अवगिरध्वे अवगिरे अवगिरावहे अवगिरामहे। समीचीनं। ततः लिटि अवजगरे अवजगराते अवजगिरिरे अवजगिरिषे अवजगराथे अवजगिरिध्वे अवजगरे अवजगिरिवहे अवजगिरिमहे। लुटि अवगरिता अवगरितारौ अवगरितारः अवगरितासे अवगरितासाथे अवगरिताध्वे अवगरिताहे अवगरितास्वहे अवगरितास्महे। लृटि अवगरिष्यते अवगरिष्येते अवगरिष्यन्ते अवगरिष्यसे अवगरिष्येथे अवगरिष्यध्वे अवगरिष्ये अवगरिष्यावहे अवगरिष्यामहे। आम्, अत्र इटः विकल्पेन दीर्घः अपि स्मर्तव्यः वृतो वा इत्यनेन। अतः लुटि इटः दीर्घपक्षे अवगरीता अवगरीतारौ अवगरीतारः अवगरीतासे अवगरीतासाथे अवगरीताध्वे अवगरीताहे अवगरीतास्वहे अवगरीतास्महे।
एवं खलु। ततः आम् आत्मनेपदपक्षे अवगरीता अवगरीतारौ क्षन्तव्यः। लृटि इटः दीर्घपक्षे अवगरीष्यते अवगरीष्येते अवगरीष्यन्ते अवगरीष्यसे अवगरीष्येथे अवगरीष्यद्भे अवगरीष्ये अवगरीष्यावहे अवगरीष्यामहे। लोटि अवगिरताम् अवगिरेताम् अवगिरन्ताम् अवगिरस्व अवगिरेथाम् अवगिरध्वम् अवगिरै अवगिरावहै अवगिरामहै। ततः लङि तत्र अवागिरत अवागिरेताम् अवागिरन्त अवागिरथाः अवागिरेथाम् अवागिरध्वम् अवागिरे अवागिरावहि अवागिरामहि। विधिलिङि तत्र अवगिरेत अवगिरेयाताम् अवगिरेरन् अवगिरेथाः अवगिरेयाथाम् अवगिरेध्वम् अवगिरेय अवगिरेवहि अवगिरेमहि। आशीर्लिङि अवगीर्षीष्ट अवगीर्षीयास्ताम् अवगीर्षीरन् अवगीर्षीष्ठाः अवगीर्षीयास्ताम् अवगीर्षीढ्वम् अवगीर्षीय अवगीर्षीवहि अवगीर्षीमहि। समीचीनम्। इटः विकल्पः अत्र भवति लिङ्गसिचोरात्मनेपदेषु इति अवगन्तव्यम्। अतः इटः पक्षे अवगरिशीष्ट अवगरिशीयास्ताम् अवगरिशीरन् अवगरिशीष्ठाः अवगरिशीयास्ताम् अवगरिशीढ्वम् अवगरिष्यीय अवगरिष्यीवहि अवगरिष्यीमहि। लुङि तत्र अवागीर्ष्ट नाम अत्रापि तदेव लिङ्गसिचौरात्मनेपदेषु इति इड्विकल्पः। इडभावे अवागीर्ष्ट अवागीर्ष्टाम् अवागीर्षुः अवागीर्षत अवागीर्ष्ठाः अवागीर्षाथाम् पुनः वदामि अवागीर्ष्ट अवागीर्षाताम् अवागीर्षत अवागीर्ष्ठाः अवागीर्षाथाम् अवागीर्ष्टुम् अवागीर्षि अवागीर्ष्वहि अवागीर्ष्मि। सिचः नैव इटः पक्षे अवागरिष्ट अवागरिषाताम् अवागरिषत अवागरिष्ठाः अवागरिषाथाम् अवागरिढ्वम् अवागरिषि अवागरिष्वहि अवागरिष्महि इति इमानि रूपाणि भवन्ति। ततः लृङि इटः ह्रस्वपक्षे अवागरिष्यत अवागरिष्येताम् अवागरिष्यन्त अवागरिष्यथाः अवागरिष्येथाम् अवागरिष्यध्वम् अवागरिष्ये अवागरिष्यावहि अवागरिष्यामहि। इटः दीर्घपक्षे वृतो वा इत्यनेन अवागरीष्यत अवागरीष्येताम् अवागरीष्यन्त अवागरीष्यथाः अवागरीष्येथाम् अवागरीष्यध्वम् अवागरीष्ये अवागरीष्यावहि अवागरीष्यामहि इति इमानि रूपाणि भवन्ति। व्याख्याता कथयति शविकरणोऽयम् अवगृणातीत्यत्र अपि आत्मनेपदमाशङ्क्याः गृणातिस्त्विति मूले गृणातिस्तु अवपूर्वो न प्रयुज्यते इति भाष्यम् कथयति व्याख्याता। एवञ्च तुदादेरेव ग्रहणमिति भावः। अतः श्नाविकरणः अत्र नैव ग्राह्यः। गृणाति गृणीतः गृणन्ति इत्यादीनि रूपाणि पठितानि आसन् खलु। सः धातुः नास्ति अत्र शविकरणः अर्थात् तौदादिक एव अत्र ग्राह्यः इति भावः। समीचीनम्। इदानीं गृधातोः विषये एव इतोपि अग्रे सूत्रम् उच्यते, सूत्रान्तरम् उच्यते। तत् सूत्रं भवति एवं समः प्रतिज्ञाने इति। तत्र समः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। प्रतिज्ञाने इति चापि सप्तम्यन्तं सप्तमी विभक्तेः एकवचनान्तं भवति। तत्र प्रकृतसूत्रं प्रति अवाद्ग्रहः इत्यतः ग्रह इत्यनुवर्तते, अवादिति तु न अनुवर्तते। यतः अत्र समः सम् इति उपसर्गस्य विषयः उच्यमानः वर्तते। अनुदात्तङ्गित आत्मनेपदम् इत्यतः आत्मनेपदमिति च अनुवर्तते। तर्हि प्रतिज्ञानार्थे सम
उपसर्गपूर्वकात् अथवा सम इत्यतः परतः गृ इति धातोः आत्मनेपदं भवति इति भावः। प्रतिज्ञानम् अभ्युपगमः अथवा स्वीकारः इति पूर्वं पठितं खलु। प्रतिजानीते अर्थात् अङ्गीकरोति, प्रतिजानीते कुरुते इति। अभ्युपगमः इत्यपि अर्थो भवति। सम्यक्। तदेव शब्दं नित्यं सङ्गिरते प्रतिजानीते इत्यर्थः। शब्दः नित्यः वर्तते इति स्वीकरोति, इति अङ्गीकरोति इति भावः। प्रति उपसर्गपूर्वकस्य क्षन्तव्यः सम् उपसर्गपूर्वकस्य गृधातोः रूपाणि वक्तव्यानि सन्ति, नोक्तानि सन्ति एतावता। अतः सङ्गिरते सङ्गिरेते सङ्गिरन्ते, सङ्गिरसे सङ्गिरेथे सङ्गिरध्वे सङ्गिरे सङ्गिरावहे सङ्गिरामहे। अत्रापि तदेव शविकरण एव ग्राह्यः। लिटि सञ्जगरे सञ्जगराते सञ्जगरिरे सञ्जगरिषे सञ्जगराथे सञ्जगरिढ्वे सञ्जगरे सञ्जगरिवहे सञ्जगरिमहे। लुटि सङ्गरिता सङ्गरितारौ सङ्गरितारः सङ्गरितासि नैव सङ्गरितासे सङ्गरितासाथे सङ्गरिताध्वे सङ्गरिताहे सङ्गरितास्वहे सङ्गरितास्महे। इतः दीर्घपक्षे ब्रूतो वा इत्यनेन सङ्गरीतासे सङ्गरीतासा क्षन्तव्यः सङ्गरीता सङ्गरीतारौ सङ्गरीतारः सङ्गरीतासे सङ्गरीतासाथे सङ्गरीताध्वे सङ्गरीताहे सङ्गरीतास्वहे सङ्गरीतास्महे। दृढि इतः ह्रस्वपक्षे सङ्गरिष्यते सङ्गरिष्येते सङ्गरिष्यन्ते सङ्गरिष्यसे सङ्गरिष्येथे सङ्गरिष्यध्वे सङ्गरिष्ये सङ्गरिष्यावहे सङ्गरिष्यामहे। इतः दीर्घपक्षे सङ्गरीष्यते सङ्गरीष्येते सङ्गरीष्यन्ते सङ्गरीष्यसे सङ्गरीष्येथे सङ्गरीष्यध्वे सङ्गरीष्ये सङ्गरीष्यावहे सङ्गरीष्यामहे। ततः अग्रे लोट्लकारः भवति। सङ्गिरतां सङ्गिरेतां सङ्गिरन्तां सङ्गिरस्व सङ्गिरेथां सङ्गिरध्वं सङ्गिरै सङ्गिरावहै सङ्गिरामहै। लङि समगिरता समगिरेतां समगिरन्त समगिरथाः समगिरेथां समगिरध्वं समगिरे समगिरावहि समगिरामहि। विधिलिङि सङ्गिरेता सङ्गिरेयातां सङ्गिरेरन् सङ्गिरेथाः सङ्गिरेयाथां सङ्गिरेध्वं सङ्गिरै सङ्गिरावहै सङ्गिरामहै। एवं खलु आशीर्लिङि। तत्र इटः पक्षे सङ्गीर्षीष्टसङ्गीर्षीयास्तां सङ्गीर्षीरन् सङ्गीर्षीष्ठाः सङ्गीर्षीयास्थां सङ्गीर्षीढ्वं सङ्गीर्षीय सङ्गीर्षीवहि सङ्गीर्षीमहि। इटः पक्षे सङ्गरिषीष्टसङ्गरिषीयास्तां सङ्गरिषीरन् सङ्गरिषीष्ठाः सङ्गरिषीयास्थां सङ्गरिषीढ्वं सङ्गरिषीय सङ्गरिषीवहि सङ्गरिषीमहि। लुङि इडभावपक्षे समगीर्ष्टसमगीर्षातां समगीर्षत समगीर्ष्ठाः समगीर्षाथां समगीर्ध्वं समगीर्षि समगीर्ष्वहि समगीर्ष्महि। सम्यक्। इटः पक्षे समगरिष्टा समगरिषातां समगिरषत पुनः वदामि समगरिष्ठ समगरिषातां समगरिषत समगरिष्ठाः समगरिषाथां समगरिध्वं
समगरिषि समगरिष्वहि समगरिष्महि समीचीनं। ततः लृङि परस्मैपदपक्षे क्षन्तव्यः लृङि अपरस्मैपदत्वं न भवति आत्मनेपदपक्षे एव इटः अभावपक्षे लृङि समगरिष्यत समगरिष्येतां समगरिष्यन्त समगरिष्यथाः समगरिष्येथां समगरिष्यध्वं समगरिष्ये समगरिष्यावहि समगरिष्यामहि। ततः इटः दीर्घपक्षे समगरीष्यत समगरीष्येतां समगरीष्यन्त समगरीष्यथाः समगरीष्येथां समगरीष्यध्वं समगरीष्ये समगरीष्यावहि समगरीष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे प्रच्युता ह्रियते। प्रतिज्ञाने किं सङ्गिरतिग्रासं व्याख्याता कथयति सङ्गिरतिग्रासम् इति भक्षयति इत्यर्थः। अत्र भक्षणार्थः वर्तते, प्रतिज्ञानार्थः नासीत्, भक्षणार्थः अस्ति इति कृत्वा प्रकृते परस्मैपदत्वमेव परस्मैपदप्रत्यये एव भवति। रूपाणि वदामः। सङ्गिरति सङ्गिरतः सङ्गिरन्ति सङ्गिरसि सङ्गिरत्थः सङ्गिरथ सङ्गिरामि सङ्गिरावः सङ्गिरामः लिटि सञ्जगार सञ्जगरतुः सञ्जगरुः सञ्जगरिथ सञ्जगरथुः सञ्जगर सञ्जगार सञ्जगर सञ्जगरिव सञ्जगरिम लुटि सङ्गरिता सङ्गरितारो सङ्गरितारः सङ्गरितासि सङ्गरितास्थः सङ्गरितास्थः सङ्गरितास्मि सङ्गरितास्वः सङ्गरितास्मः इटः दीर्घपक्षे सङ्गरीता सङ्गरीतारो सङ्गरीतारः सङ्गरीतासि सङ्गरीतास्थः सङ्गरीतास्थः सङ्गरीतास्मि सङ्गरीतास्वः सङ्गरीतास्मः लृटि सङ्गरिष्यति सङ्गरिष्यतः सङ्गरिष्यन्ति सङ्गरिष्यसि सङ्गरिष्यत्थः सङ्गरिष्यथः सङ्गरिष्यामि सङ्गरिष्यावः सङ्गरिष्यामः इटः दीर्घपक्षे सङ्गरीष्यति सङ्गरीष्यतः सङ्गरीष्यन्ति सङ्गरीष्यसि सङ्गरीष्यथः सङ्गरीष्यथः सङ्गरीष्यामि सङ्गरीष्यावः सङ्गरीष्यामः लोटि सङ्गिरतु सङ्गिरतात् सङ्गिरतां सङ्गिरन्तु सङ्गिरसङ्गिरतात् सङ्गिरतं सङ्गिरत सङ्गिराणि सङ्गिराव सङ्गिराम लङि समगिरत् समगिरतां समगिरं समगिरः समगिरतं समगिरत समगिरं समगिराव समगिराम विधिलिङि सङ्गिरेत् सङ्गिरेतां सङ्गिरेयुः सङ्गिरेः सङ्गिरेतं सङ्गिरेत सङ्गिरेयं सङ्गिरेव सङ्गिरेम आशिलिङि सङ्गीर्यात् सङ्गीर्यास्तान् सङ्गीर्यासुः सङ्गीर्याः सङ्गीर्यास्तं सङ्गीर्यास्ता सङ्गीर्यासं सङ्गीर्यास्व सङ्गीर्यास्म लुङि समगारीत् समगारिष्टां समगारिषुः समगारीः समगारिष्टं समगारिष्टा समगारिषं समगारिष्व समगारिष्म लृङि समगरीष्यत् आदौ इटः ह्रस्वपक्षे वदामः समगरिष्यत् समगरिष्यत् समगरिष्यतां समगरिष्यन् समगरिष्यः समगरिष्यतं समगरिष्यत समगरिष्यं समगरिष्याव समगरिष्यामः आत्मनेपदपक्षे क्षन्तव्यः इटः दीर्घपक्षे समगरीष्यत् समगरीष्यतां समगरीष्यन् समगरीष्यः समगरीष्यतं समगरीष्यत समगरीष्यं समगरीष्याव समगरीष्यामः इमानि रूपाणि भवन्ति। अग्रे कः विचारः अस्ति ग्रन्थे इति पश्यामः। एवं चरधातोः विषये विशेषः उच्यमानः वर्तते। अग्रे व्याख्याता इङ्गितं करोति सूत्रं प्रति उदश्चरः मूले पश्यामश्चेत् उदश्चरः सकर्मकात् इत्यस्य सूत्रम्। तत्र उदः इति पञ्चम्यन्तं पञ्चमी विभक्तेः एकवचनान्तं भवति। चरः इत्यपि पञ्चम्यन्तं भवति। पञ्चमी विभक्तेः एकवचनान्तं सकर्मकात् इत्यपि पञ्चमी विभक्तेः एकवचनान्तं भवति।
सम्यक्। अनुदात्तङ्गितात्मनेपदमित्यतः आत्मनेपदमित्यनुवर्तते। व्याख्याता सूत्रार्थं कथयति। उत पूर्वात् चरधातोः सकर्मकात् आत्मनेपदमित्यर्थः। चरगतिभक्षणयोः भवति खलु धातुः, गतौ भक्षणे च, एवं खलु। तत्र उदाह्रियते धर्मम् उच्यरते। कोऽर्थः कथयति मूले एव उल्लङ्घ्य गच्छति इत्यर्थः। अत्र सकर्मकत्वं वर्तते उद उपसर्गपूर्वकस्य चरधातोः। अतः अत्र रूपाणि वदामः। लटि उच्चरते उच्चराते उच्चरते उच्चरेते उच्चरन्ते उच्चरसे उच्चरेथे उच्चरध्वे उच्चरे उच्चरावहे उच्चरामहे। लिटि उच्चेरे उच्चेराते उच्चेचिरे उच्चेरिरे उच्चेरिषे उच्चेराथे उच्चेरिध्वे उच्चेरे उच्चेरिवहे उच्चेरिमहे। सम्यक्। लिटि लुटि उच्चरिता उच्चरितारु उच्चरितारः उच्चरितासे उच्चरितासाथे उच्चरिताध्वे उच्चरिताहे उच्चरितास्वहे उच्चरितास्महे। लृटि उच्चरिष्यते उच्चरिष्येते उच्चरिष्यन्ते उच्चरिष्यसे उच्चरिष्येथे उच्चरिष्यध्वे उच्चरिष्ये उच्चरिष्यावहे उच्चरिष्यामहे। लोटि उच्चरताम् उच्चरेताम् उच्चरन्ताम् उच्चरस्व उच्चरेथाम् उच्चरध्वम् उच्चरै उच्चरावहै उच्चरामहै। लै उदचरत उदचरेताम् उदचरन्त उदचरथाः उदचरेथाम् उदचरध्वम् उदचरे उदचरावहि उदचरामहि। विधिनि उच्चरेत उच्चरेयाताम् उच्चरेरम् उच्चरेथाः उच्चरेयाथाम् उच्चरेध्वम् उच्चरेय उच्चरेवहि उच्चरेमहि। आशिलिङ्गि उच्चरिशीष्ट उच्चरिशीयास्ताम् उच्चरिशीरम् उच्चरिशीष्ठाः उच्चरिशीयास्थाम् उच्चरिशीढ्वम् उच्चरिशीय उच्चरिष्यीवहि उच्चरिष्यीमहि। लुङि उदचरिष्ट उदचरिषाताम् उदचरिषत उदचरिष्ठाः उदचरिषाथाम् उदचरिढ्वम् उदचरिषि उदचरिष्वहि उदचरिष्महि। लृङि उदचरिष्यत उदचरिष्येताम् उदचरिष्यन्त उदचरिष्यथाः उदचरिष्येथाम् उदचरिष्यध्वम् उदचरिष्ये उदचरिष्यावहि उदचरिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। सम्यक्। अग्रे कथयति। सकर्मकात् किं बाष्पम् उच्चरति। अत्र उद उपसर्गपूर्वकस्य चरधातोः सकर्मकत्वं नास्ति। बाष्पम् उच्चरति कोऽर्थः उपरिष्टात् गच्छति इत्यर्थः। उपरिष्टात् गच्छति बाष्पम्। तद् धातोः अर्थान्तरे वृत्तेः इति कारणात् अत्र सकर्मकस्यापि अकर्मकत्वं धातोः भवति। अतः अत्र परस्मैपदत्वमेव भवति। अस्तु। समोपसर्गपूर्वकस्य चरधातोः रूपाणि वदामः। लटि उच्चरति उच्चरतः उच्चरन्ति उच्चरसि उच्चरत्थः उच्चरथ उच्चरामि उच्चरावः उच्चरामः। यद्यपि सर्वेषु लकारेषु सर्वेषु वचनेषु रूपाणां सङ्गतिः नापि स्यात्, प्रयोगसङ्गतिः नापि स्यात्। यथा आशीर्लिङ्गि अथवा अन्येषु अपि लकारेषु अथवा बाष्पम् उच्चरामि कथं सङ्गतिः कर्तव्या। तथापि रूपाणि अथवा तादृशी कदाचित् विवक्षा कस्मिंश्चित् प्रसङ्गे भवति यदि प्रयोगः शक्येत, अतः रूपाणाम् अभ्यासोऽपि भवति, अस्माकं तत्र विषयस्य दार्ढ्यमपि भवति। एतदर्थं रूपाणि अवश्यं वक्तव्यानि। अस्तु। लिटि उच्चचार उच्चेरतुः उच्चेरुः उच्चेरिथ उच्चेरथुः उच्चेर उच्चचार उच्चचर उच्चेरिव उच्चेरिम। अत एकल्मदिनादेशादिर्लिटि स्मर्तव्यमस्तु। एत्वाभ्यासलोपो इत्यर्थः भवतु। लुटि उच्चरिता उच्चरितारु उच्चरितारः उच्चरितासि उच्चरितास्थः उच्चरितास्थ उच्चरितास्मि उच्चरितास्वः उच्चरितास्मः। लृटि
उच्चरिष्यति उच्चरिष्यतः उच्चरिष्यन्ति उच्चरिष्यसि उच्चरिष्यत्थः उच्चरिष्यथ उच्चरिष्यामि उच्चरिष्यावः उच्चरिष्यामः। लोटी उच्चरतु उच्चरतात् उच्चरताम् उच्चरन्तु उच्चर उच्चरतात् उच्चरतम् उच्चरत उच्चराणि उच्चराव उच्चराम। लङि उदचरत् उदचरताम् उदचरन् उदचरः उदचरतम् उदचरत उदचरम् उदचराव उदचराम। विधिलिङ्गि उच्चरेत् उच्चरेताम् उच्चरेयुः उच्चरेः उच्चरेतम् उच्चरेत उच्चरेयम् उच्चरेव उच्चरेम। आशिलिङ्गि उच्चर्यात् उच्चर्यास्ताम् उच्चर्यासुः उच्चर्याः उच्चर्यास्तम् उच्चर्यास्त उच्चर्यासम् उच्चर्यास्व उच्चर्यास्म। लुङि उदचारीत् उदचारिष्टाम् उदचारिषुः उदचारीः उदचारिष्टम् उदचारिष्ट उदचारिषम् उदचारिष्व उदचारिष्म। लृङि उदचरिष्यत् उदचरिष्यताम् उदचरिष्यन् उदचरिष्यः उदचरिष्यतम् उदचरिष्यत उदचरिष्यम् उदचरिष्याव उदचरिष्यामः। एवमत्र रूपाणि भवन्ति। चरधातोः विषये इतोपि अग्रे उच्यते। व्याख्याता इङ्गितं करोति समस्तृतीया। मूले पश्यामश्चेत् अग्रे सूत्रं वर्तते समस्तृतीया युक्तात् इति। समः इति पञ्चम्यन्तं तृतीया युक्तात् इति पञ्चम्यन्त इत्यपि पञ्चम्यन्तम्। तृतीयया युक्तः तृतीया युक्तः तस्मात् तृतीया युक्तात् इत्येवं विग्रहः अत्र द्रष्टव्यः। सम्यक् अस्तु। आं प्रकृते उदश्चरः सकर्मकात् इत्यतः च्यरः इत्यनु वर्तते। ततः अनुदात्तङ्गितात्मनेपदमित्यतः आत्मनेपदमिति अनुवर्तते। व्याख्याता कथयति सकर्मकादिति निवृत्तं सूत्रार्थं कथयति सम्पूर्वात् तृतीयान्त समभिव्याहृतात् चरेः आत्मनेपदमित्यर्थः। एवम् अस्तु। उदाहरणं पश्यामः। रथेन संचरते तृतीयान्तसमभिव्याहृतत्वम् अत्र वाक्ये वर्तते। तत् किं रथेन एवं खलु। अतः अत्र अपि रूपाणि वदामः। लटि सञ्चरते सञ्चरेते सञ्चरन्ते सञ्चरसे सञ्चरेथे सञ्चरध्वे सञ्चरे सञ्चरावहे सञ्चरामहे। नाम रथेन विचरणं करोति इति भावः। अस्तु। लिटि सञ्चेराते सञ्चेरिरे खलु। लिटि प्रथमपुरुषस्य एकवचने तु सञ्चेरे इति। अस्तु। सञ्चेरे सञ्चेराते सञ्चेरिरे सञ्चेरिषे सञ्चेराथे सञ्चेरिढ्वे सञ्चेरे सञ्चेरिवहे सञ्चेरिमहे। लुटि सञ्चरिता सञ्चरितारो सञ्चरितारः सञ्चरितासे सञ्चरितासाथे सञ्चरिताध्वे सञ्चरिताहे सञ्चरितास्वहे सञ्चरितास्महे। लृटि सञ्चरिष्यते सञ्चरिष्येते सञ्चरिष्यन्ते सञ्चरिष्यसे सञ्चरिष्येथे सञ्चरिष्यध्वे सञ्चरिष्ये सञ्चरिष्यावहे सञ्चरिष्यामहे। लोटि सञ्चरतां सञ्चरेतां सञ्चरन्तां सञ्चरस्व सञ्चरेथां सञ्चरध्वं सञ्चरै सञ्चरावहै सञ्चरामहै। लङि समचरता समचरेतां समचरन्त समचरथाः समचरेथां समचरध्वं समचरे समचरावहि समचरामहि। विधिलिङ्गि सञ्चरेत सञ्चरेयातां सञ्चरेरन् सञ्चरेथाः सञ्चरेयाथां सञ्चरेध्वं सञ्चरेय सञ्चरेवहि सञ्चरेमहि। आशिलिङ्गि सञ्चरिषीष्ठ सञ्चरिषीयास्तां सञ्चरिषीरन् सञ्चरिषीष्ठाः सञ्चरिषीयास्थां सञ्चरिषीढ्वं सञ्चरिषीय सञ्चरिषीवहि सञ्चरिषीमहि। लुङि समचरिष्ठ समचरिषातां समचरिषत समचरिष्ठाः समचरिषाथां समचरिढ्वं समचरिषि समचरिष्वहि समचरिष्महि। लृङि समचरिष्यत समचरिष्येतां समचरिष्यन्त समचरिष्यथाः समचरिष्येथां समचरिष्यध्वं समचरिष्ये समचरिष्यावहि समचरिष्यामहि। इमानि अत्र रूपाणि भवन्ति।
व्याख्याता कथयति तृतीया युक्तादिति किं रथिकाः सञ्चरन्ति। अत्र प्रथमा युक्तत्वं वर्तते, प्रथमान्तञ्च किं रथिकाः तदेव कथयति। अत्र यद्यपि रथेन इत्यर्थात् गम्यते, तथापि तृतीयान्तश्रवणाभावान्नात्मनेपदम् एतदर्थमेव योगग्रहणं। समस्ततृतीया युक्तात्, युक्तात् इति योगग्रहणमिति भावः। अन्यथा तृतीयया इत्येव अवक्ष्यत्, परन्तु तथा तु नोक्तवान् खलु, युक्तात् इत्युक्तवान्। अतः तृतीयान्तं पदम् अवश्यम् अपेक्षितं। कथयति सकर्मकात् अपि एतदात्मनेपदं भवति अविशेषात्। अतएव तृतीया युक्तादिति किम् उभौ लोकौ सञ्चरसीमं चामुं च लोकम् इति भाष्यं सङ्गच्छते। नाम सकर्मकादपि इदमात्मनेपदं भवत्येव इति भाष्यस्थः कश्चन विचारः अत्र उपस्थापितः वर्तते। सम्यक्। इदानीम् अग्रिमं सूत्रं वयं पश्यामः। व्याख्याता कथयति दाणश्च सा, मूले पश्यामश्चेत् सूत्रं भवति दाणश्च सा चेच्चतुर्थ्यर्थे। एवं खलु। तत्र दाणः इति पञ्चम्यन्तं, च इति अव्ययं, सा इति प्रथमान्तं, चेत् इति अव्ययं, चतुर्थ्यर्थे इति सप्तम्यन्तं। चतुर्थ्याः अर्थः, चतुर्थ्यर्थः, तस्मिन् चतुर्थ्यर्थे एवं षष्ठीसमासः अत्र ज्ञेयः। एवं खलु। कथयति व्याख्याता समस्तृतीया युक्तात् इत्यनुवर्तते तदाह सम्पूर्वादिति सूत्रार्थः द्रष्टव्यः। आत्मनेपदमित्यपि अनुवर्तते। नैव तथा न तत्र सत्यं यतोहि समनन्तरम् आत्मनेपदप्रकरणस्थमेव सूत्रं। सम्यक्, अहं भ्रान्तः। आत्मनेपदम् अनुदात्तं यत आत्मनेपदमित्यतः आत्मनेपदमित्यपि अनुवर्तते। सूत्रार्थः द्रष्टव्यः मूले। सम्पूर्वात् दाणः, कः धातुः? दाणधातुः। दाणः तृतीयान्तेन युक्तात्, नाम तृतीयान्तेन युक्तः स्यात् दाणधातुः। उक्तं स्यात्, उक्तं किं स्यात्? व्याख्याता कथयति उक्तं स्यादिति आत्मनेपदमित्यर्थः। आत्मनेपदविधानं भवति इति भावः। सा च तृतीया चेत् चतुर्थ्यर्थे, यदि सा तृतीया चतुर्थ्यर्थे भवति तर्हि। इदं सर्वमपि अस्माभिः कारकप्रकरणे पठितम् अस्ति। अशिष्टव्यवहारे दाणः प्रयोगे चतुर्थी वाच्या। एवं खलु। आत्मनेपदविधानमेव अत्र पठ्यमानमस्ति, तावानेव विशेषः। इदमात्मनेपदविधानं तत्रापि स्मृतम् आसीत् इति अहं स्मरन्नस्मि। अस्तु। व्याख्याता कथयति सा चेदिति तच्छब्देन तृतीया परामृश्यते तदाह तृतीया चेदिति उदाह्रियते। दास्या संयच्छते। व्याख्याता कथयति अशिष्टव्यवहारे दाणः प्रयोगे चतुर्थ्यर्थे तृतीया वाच्या इति। तृतीया एवं खलु। अतः संयच्छते, दास्या संयच्छते, कामुकः इति आसीत् खलु तत्र। वस्तुतः दास्यै, दास्याः कृते व्यभिचारार्थं धनादिकं किमपि ददाति इति भावः, परन्तु तत्र तृतीया विभक्तिः भवति। सम्यक्। अतः रूपाणि वदामः। तत्र यच्छादेशः शिति परतः भविष्यति, अन्यथा न। लटि संयच्छते, संयच्छेते, संयच्छन्ते, संयच्छसे, संयच्छेथे, संयच्छध्वे, संयच्छे, संयच्छावहे, संयच्छामहे। लिटि सन्ददते, सन्ददाते, सन्ददिरे, सन्ददिशे, सन्ददाथे। एवं खलु। सन्ददिध्वे, सन्ददे, सन्ददिवहे, सन्ददिमहे। एवं खलु। ततः लुटि सन्दाता, सन्दातारौ, सन्दातारः, सन्दातासे, सन्दातासाथे, सन्दाताध्वे, सन्दाताहे, सन्दातास्वहे, सन्दातास्महे। लुटि सन्दास्यते, सन्दास्येते, सन्दास्यन्ते, सन्दास्यसे, सन्दास्येथे, सन्दास्यध्वे, सन्दास्ये, सन्दास्या,
वहे संदास्यामहे। लोटी। संयच्छतां संयच्छेतां संयच्छन्तां संयच्छस्व संयच्छेथां संयच्छध्वं संयच्छै संयच्छावहै संयच्छामहि। लङि। समयच्छत समयच्छेतां समयच्छन्त समयच्छथाः समयच्छेथां समयच्छध्वं समयच्छे समयच्छावहि समयच्छामहि। ततश्च विधिलिङि। संयच्छेत संयच्छेयातां संयच्छेरन् संयच्छेथाः संयच्छेयाथां संयच्छेध्वं संयच्छेया संयच्छेवहि संयच्छेमहि। लुङि। संदासीष्ठसंदासीयास्तां क्षन्तव्य आशीलिङि। संदासीष्ठसंदासीयास्तां संदासीरन् संदासीष्ठाः संदासीयास्थां संदासीढ्वं संदासीय संदासीवहि संदासीमहि। ततः लुङि। समदिष्ट समदिशातां समदिशत समदिष्ठाः समदिशाथां समदिष्ठं समदिशि समदिष्वहि समदिष्महि। लृङि। समदास्यत समदास्येतां समदास्यन्त समदास्यथाः समदास्येथां समदास्यध्वं समदास्ये समदास्यावहि समदास्यामहि इति इमानि रूपाणि अत्र भवन्ति। इदानीम् अग्रे कश्चन विचारः पठनीयः वर्तते। तदर्थं व्याख्यात्रा पूर्वपक्षः अथवा अवतरणिका काचित् निबध्यमाना वर्तते, तां पठामः। कथयति। ननु रथेन समुदाचरते इत्यत्र समस्तृतीयायुक्तात् इति पूर्वसूत्रस्य न प्रवृत्तिः। कुतः? आङः व्यवहितत्वेन सम्पूर्वकत्वाभावात्। यतः आङ् इति अपि सम् इत्येव नास्ति, आङ् इत्यपि अस्ति खलु। अतः उपसर्गस्तु तत्र चरधातोः पूर्वं सम् अपेक्षितः, अत्र तु आङ् इति वर्तते। कथयति। तस्मादिच्चित्तरस्य इति परिभाषया समः इति पञ्चम्याः चरेः अव्यवहितपरत्वलाभात्। एवं खलु। तस्मादिच्चित्तरस्य पञ्चमीनिर्देशेन विधीयमानं कार्यं वर्णान्तरेण अव्यवहितस्य परस्य बोध्यम् इति खलु पठितम्। अतः समः परतः अव्यवहित एव खलु एतद् चर इति अपेक्षितः खलु। अतः कथं समुदाचरते इति भवेत्। आङः व्यवधानात् कथयति। तथा दास्यां सम्प्रयच्छते इत्यत्रापि दाणश्च सा चेत् चतुर्थ्यर्थे इति कथं प्रवर्तते। कुतः? प्रशब्देन व्यवधानात् इत्यत आह। प्रशब्देन व्यवधानं खलु भवति वा न वा? सम्प्रयच्छते इत्यपि प्रयोगः अपेक्षितः, समुदाचरते इत्यपि प्रयोगः अपेक्षितः, परन्तु उभयत्रापि नाम एकत्र आङाव्यवधानं वर्तते समः चरेः च मध्ये। सम्प्रयच्छते इत्यत्र प्रेण अर्थात् प्र इति उपसर्गेण व्यवधानं वर्तते, सम् अपि च यच्छति धातोः मध्ये। उदश्चरः सकर्मकादित्यत्र समः इत्यस्य प्रसङ्गः भवति। समस्तृतीयायुक्तात् इत्यत्र तु समः इति साक्षात् पठितमेव अस्ति। उदश्चरः सकर्मकादित्यत्र अनुवृत्त्या समः प्रतिज्ञाने इत्यतः लभ्यते। अतः सतोः अनयोः व्यवधानयोः अनयोः द्वयोः आङः प्र इत्येतस्य च व्यवधाने सति कथं वा प्रकृते आत्मनेपदविधानं स्यात्। सम्प्रयच्छते समुदाचरते इत्यादयः प्रयोगाः कथं वा सिद्धिं गच्छेयुः इति इत्यत आह पूर्वसूत्रे समिति षष्ठीति। सम्यक्। अत्र यत् समाधानम् उच्यमानं वर्तते तत्समाधानं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव अस्माभिः उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ती चणैर्गुण्यैर्महर्षिभिर्हर्दिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां। पूर्वार्धे कथिता स्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च
आत्मनेपदप्रकरणस्यास्य अस्माकं क्रमे एष 14 पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।